द्वितीयः पाठः मेघो वर्षति वादळ वर्षे छे। मेघो वर्षति प्रवहति नीरम् मेघो वर्षति प्रवहति नीरम् तृषति कृषिकः गच्छति गोष्ठम् तृषति कृषिकः गच्छति गोष्ठम् नयति च वृषभम् अलमपि वहति नयति च वृषभम् अलमपि वहति कर्षति क्षेत्रं वपति च बीजं कर्षति क्षेत्रं वपति च बीजम् रोहति सस्यं फलति प्रकामम् रोहति सस्यं फलति प्रकामम् भवति समृद्धि मनुकुलवृद्धि भवति समृद्धि मनुकुलवृद्धि